अथ श्रीलक्ष्मीनृसिंहस्तोत्रम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोत लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र मरुदर्क किरीटकोटि सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोरगहने चरतो मुरारे मारोग्रभीकर मृगप्रबलार्धितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमतिघोरमगाधमूलम् सम्प्राप्य दुःखशत सर्प समाकुलस्य दीनस्य देव कृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रह ग्रसन निग्रह विग्रहस्य व्यग्रस्य रागरसनोर्निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघबीजमनन्तकर्म शाखाशतम् कर्णपत्रमनङ्गपुष्पम् आरुह्य दुःखफलितम् पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प घनवक्त्र भयोग्र तीव्र दंष्ट्राकराल विषदग्ध विनष्टमूर्ते नागारिवाहन सुधाब्धिनिवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनातुरभीकरोरो ज्वालावलीभिरतिदग्धतनूरुहस्य त्वत्पादपद्मसरसी शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थपडिशार्थजशोपमस्य प्रोत्खण्डित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पिष्ट मर्म वपुषः सकलार्तिनाश प्राणप्रयाण भवभीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृत विवेक महाघनस्य चोरैः प्रभो बलिभिरिन्द्रिय नामधेयैः मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो वैकुण्ठ कृष्ण मधुसूदन पुष्कराक्ष ब्रह्मण्य केशव जनार्दन वासुदेव देवेश देहि कृपणस्य करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयावलम्ब्य तिष्ठन् वामे करेण वरदाभयपद्मचिह्नम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर निमज्जनमुह्यमानम् दीनम् विलोकय विभो करुणानिधे माम्। प्रह्लाद खेद परिहार परावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वागले यमभटा बहुरर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतम् माम्। एकाकिनम् परवशम् चकितम् दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासादि भागवत पुङ्गव हन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। यन्माययोर्जित वपुः प्रचुर प्रवाह मग्नम् शरण्य वितरोरु करावलम्बम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रम् कृतम् सुखकरम् विशङ्करेण। इति श्रीमत् शङ्कराचार्यकृतम् श्रीलक्ष्मी नृसिंह स्तोत्रम् सम्पूर्णम्।